ॐ श्री शनि स्तोत्रम्। सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः। छायाद्गर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान्। एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः। एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टमगतोऽप्येष भवेदेकादश स्थवात्। शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम्। प्रत्यहं प्रातरुत्थाय यः पठेतु शनैः स्तवम् तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुस्तोत्रम्। राहुर्दानवमन्त्री च सिंहिका चित्तवन्दनः। अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः। रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः। ग्रहराजा सुधापायी राकातिथ्यविलासुकः। कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः। विधुन्तुदः संहिकेयो घोररूपो महाबलः। ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः। पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यन्ति केवलम्। आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुस्तथा ददाति राहुस्तस्मै यः पठते स्तोत्रमुत्तमम्। सततं पठते यस्तु जीवेत् वर्षशतं नरः। श्रीकेतुस्तोत्रम्। संहिकेयो धूमनाम दीर्घाङ्गो बहुरूपवान्। स्कन्दरूपतनुः केतुर्महाभीमग्रहो ग्रहः। शेषग्राहाख्यो नवग्रहश्चेति द्विजोत्तमः। केतुना न चारुनामानि कथितानि मया तव। केतुप्रीतिकरण्याहु पुत्रसम्पत्प्रदानि च। नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः। पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः। नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाग्रहास्तस्य सूर्यचन्द्रादयो द्विज। धनं धान्यं धरां धर्मं कीर्तिर्मायुर्यशः श्रियं। पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम्। अन्तकाले च गङ्गायां मरणं ददति ध्रुवं। दुःस्वप्ननाशनाः सर्वे ज्ञातिश्रेष्ठप्रसाधकाः। पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः। श्रीनवग्रहस्तोत्रम्। जपाकुसुमसङ्कासं कासपेयं महाद्युतिं तमूरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधे शङ्खतुषाराभं श्रीरुदार्णवसम्भवं। नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं। धरणे गर्भसम्भूतं विद्युत्कान्तिसमप्रभं। कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियङ्गुकलिकाश्यामं रूपेणा प्रतिमं बुधं। सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं। बुद्धिभूतां त्रिलोकेशं तं नमामि बृहस्पतिं। हेमकुन्दवृणालाभं दैत्यानां परमं गुरुं। सर्वशास्त्रप्रवक्तारं
भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिका गर्भसम्भूतं तं राहुं प्रणमाम्यहम् पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारेन्द्रपाणां च भवेद्दुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजाः पीडास्तस्कराग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायाद्गर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टमगतोऽप्येष भवेदेकादश स्थवात् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम् प्रत्यहं प्रातरुत्थाय यः पठेतु शनैः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम् श्रीराहुस्तोत्रम् राहुर्दानवमन्त्री च सिंहिका चित्तवन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजा सुधापायी राकातिथ्यविलासुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुन्तुदः संहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यन्ति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुस्तथा ददाति राहुस्तस्मै यः पठते स्तोत्रमुत्तमम् सततं पठते यस्तु जीवेत् वर्षशतं नरः श्रीकेतुस्तोत्रम् संहिकेयो धूमनाम दीर्घांगो बहुरूपवान् स्कन्दरूपतनुः केतुर्महाभीमग्रहो ग्रह शेषग्राहाख्यो नवग्रहश्चेति द्विजोत्तम केतुना न चारुनामानि कथितानि मया तव केतुप्रीतिकरण्याहु पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाग्रहास्तस्य सूर्यचन्द्रादयो द्विज धनं धान्यं धरां धर्मं कीर्तिर्मायुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददति ध्रुवं दुःस्वप्ननाशनाः सर्वे जातिश्रेष्ठप्रसाधकाः पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः श्रीनवग्रहस्तोत्रम्
जपाकुसमसङ्कासं कासपेयं महाद्युतिं तमूरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधे शङ्खतुषाराभं श्रीरुदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं धरणे गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतां त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दवृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिका गर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारीन्द्रपाणां च भवेद्दुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजाः पीडास्तस्कराग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायाद्गर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टमगतोऽप्येष भवेदेकादश स्थवात् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजं प्रत्यहं प्रातरुत्थाय यः पठेतु शनैः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम् श्रीराहुस्तोत्रम् राहुर्दानवमन्त्री च सिंहिका चित्तवन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजा सुधापायी राकातिथ्यविलासुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुन्तुदः संहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यन्ति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुस्तथा ददाति राहुस्तस्मै यः पठते स्तोत्रमुत्तमं सततं पठते यस्तु जीवेत् वर्षशतं नरः श्रीकेतुस्तोत्रम् संहिकेयो धूमनाम दीर्घांगो बहुरूपवान् स्कंदरूपतनुः केतुर्महाभीमग्रहो ग्रह शेषग्राहाख्यो नवग्रहश्चेति द्विजोत्तम केतुना न चारुनामानि कथितानि मया तव
केतुप्रीतिकरण्याहु पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाग्रहस्तस्य सूर्यचन्द्रादयो द्विज धनं धान्यं धरां धर्मं कीर्तिर्मायुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददति ध्रुवं दुःस्वप्ननाशनाः सर्वे ज्ञातिश्रेष्ठप्रसाधकाः पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः श्रीनवग्रहस्तोत्रम् जपाकुसुमसङ्कासं कासपेयं महाद्युतिं तमूरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधे शङ्खतुषाराभं श्रीरुदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं धरणे गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतां त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दवृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिका गर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारीनृपाणां च भवेद्दुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजाः पीडास्तस्कराग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायाद्गर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टमगतोऽप्येष भवेदेकादश स्थवात् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजं प्रत्यहं प्रातरुत्थाय यः पठेतु शनैः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम् श्रीराहुस्तोत्रम् राहुर्दानवमन्त्री च सिंहिका चित्तवन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजा सुधापायी राकातिथ्यविलासुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुन्तुदः संहिकेयो
घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः 25 नामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यन्ति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुस्तथा ददाति राहुस्तस्मै यः पठते स्तोत्रमुत्तमं सततं पठते यस्तु जीवेत वर्षशतं नरः। श्रीकेतुस्तोत्रम् संहिकेयो धूमनाम दीर्घांगो बहुरूपवान् स्कंदरूपतनुः केतुर्महाभीमग्रहो ग्रह शेषग्राहाख्यो नवग्रहश्चेति द्विजोत्तम केतूनां चारुनामानि कथितानि मया तव केतुप्रीतिकरण्याहु पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाग्रहस्तस्य सूर्यचन्द्रादयो द्विज धनं धान्यं धरां धर्मं कीर्तिर्मायुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददति ध्रुवं दुःस्वप्ननाशनाः सर्वे ज्ञातिश्रेष्ठप्रसाधकाः पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः। श्रीनवग्रहस्तोत्रम् जपाकुसुमसङ्कासं कासपेयं महाद्युतिं तमूरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधे शङ्खतुषाराभं श्रीरुदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं धरणे गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतां त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दवृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारीनृपाणां च भवेद् स्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम् ग्रहनक्षत्रजाः पीडास्तस्कराग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायाद्गर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टमगतोऽप्येष भवेदेकादश स्थवात् शनिवारे तु सम्पूज्य
शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम् प्रत्यहं प्रातरुत्थाय यः पठेतु शनैः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुस्तोत्रम्। राहुर्दानवमन्त्री च सिंहिका चित्तवन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजा सुधापायी राकातिथ्यविलासुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुन्तुदः संहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यन्ति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुस्तथा ददाति राहुस्तस्मै यः पठते स्तोत्रमुत्तमं सततं पठते यस्तु जीवेत वर्षशतं नरः। श्रीकेतुस्तोत्रम्। संहिकेयो धूमनाम दीर्घांगो बहुरूपवान् स्कन्दरूपतनुः केतुर्महाभीमग्रहो ग्रह शेषग्राहाख्यो नवग्रहश्चेति द्विजोत्तम केतूनां चारुनामानि कथितानि मया तव केतुप्रीतिकरण्याहु पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाग्रहास्तस्य सूर्यचन्द्रादयो द्विज धनं धान्यं धरां धर्मं कीर्तिर्मायुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददते ध्रुवं दुःस्वप्ननाशनाः सर्वे ज्ञातिश्रेष्ठप्रसाधकाः पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः। श्रीनवग्रहस्तोत्रम्। जपाकुसुमसङ्कासं कासपेयं महाद्युतिं तमूरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्कतुषाराभं श्रीरुदारणवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं धरणे गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतां त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दवृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिका गर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं
यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेद् स्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम् ग्रहनक्षत्रजाः पीडास्तस्कराग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायाद्गर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टमगतोऽप्येष भवेदेकादश स्थवात् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम् प्रत्यहं प्रातरुत्थाय यः पठेतु शनैः स्तवम् तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम् श्रीराहुस्तोत्रम् राहुर्दानवमन्त्री च सिंहिका चित्तवन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजा सुधापायी राकातिथ्यविलासुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुन्तुदः संहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः पञ्चविंशति नामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यन्ति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुस्तथा ददाति राहुस्तस्मै यः पठते स्तोत्रमुत्तमम् सततं पठते यस्तु जीवेत् वर्षशतं नरः श्रीकेतुस्तोत्रम् संहिकेयो धूमनाम दीर्घांगो बहुरूपवान् स्कन्दरूपतनुः केतुर्महाभीमग्रहो ग्रह शेषग्राहाख्यो नवग्रहश्चेति द्विजोत्तम केतूनां चारुनामानि कथितानि मया तव केतुप्रीतिकरण्याहु पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाग्रहास्तस्य सूर्यचन्द्रादयो द्विज धनं धान्यं धरान् धर्मं कीर्तिर्मायुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददते ध्रुवं दुःस्वप्ननाशनाः सर्वे ज्ञातिश्रेष्ठप्रसाधकाः पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः श्रीनवग्रहस्तोत्रम् जपाकुसमसङ्कासं कासपेयं महाद्युतिं तमूरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधे शङ्खतुषाराभं श्रीरुदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं धरणे गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं
सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं। बुद्धिभूतां त्रिलोकेशं तं नमामि बृहस्पतिं। हिमकुन्दवृणालाभं दैत्यानां परमं गुरुं। सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं। छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं। सिंहिका गर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं। रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति। नरनारी नृपाणां च भवेद्दुः स्वप्ननाशनम्। ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम्। ग्रहनक्षत्रजाः पीडास्तस्कराग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः। सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः। छायाद्गर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान्। एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः। एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टमगतोऽप्येष भवेदेकादश स्थवात्। शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम्। प्रत्यहं प्रातरुत्थाय यः पठेतु शनैः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः। इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुस्तोत्रम्। राहुर्दानवमन्त्री च सिंहिका चित्तवन्दनः। अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः। रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः। ग्रहराजा सुधापायी राकातिथ्यविलासुकः। कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः। विधुन्तुदः संहिकेयो घोररूपो महाबलः। ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः। 25 नामानि स्मृत्वा राहुं सदा नरः। यः पठेन्महती पीडा तस्य नश्यन्ति केवलम्। आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुस्तथा। ददाति राहुस्तस्मै यः पठते स्तोत्रमुत्तमम्। सततं पठते यस्तु जीवेत् वर्षशतं नरः। श्रीकेतुस्तोत्रम्। संहिकेयो धूमनाम दीर्घाङ्गो बहुरूपवान्। स्कन्दरूपतनुः केतुर्महाभीमग्रहो ग्रहः। शेषग्राहाख्यो नवग्रहश्चेति द्विजोत्तमा। केतूनां चारुनामानि कथितानि मया तव। केतुप्रीतिकरण्याहु पुत्रसम्पत्प्रदानि च। नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः। पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः। नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः। प्रदक्षिणाग्रहास्तस्य सूर्यचन्द्रादयो द्विज। धनं धान्यं धरां धर्मं कीर्तिर्मायुर्यशः श्रियं।
पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददति ध्रुवं दुःस्वप्ननाशनाः सर्वे ज्ञातिश्रेष्ठप्रसाधकाः पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः। श्रीनवग्रहस्तोत्रम् जपाकुसुमसङ्कासं कासपेयं महाद्युतिं तमूरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्कतुषाराभं श्रीरुदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं धरणे गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतां त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दवृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिका गर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारीन्द्रपाणां च भवेद्दुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम् ग्रहनक्षत्रजाः पीडास्तस्कराग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायाद्गर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टमगतोऽप्येष भवेदेकादश स्थवात् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजं प्रत्यहं प्रातरुत्थाय यः पठेतु शनैः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम् श्रीराहुस्तोत्रम् राहुर्दानवमन्त्री च सिंहिका चित्तवन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजा सुधापायी राकातिथ्यविलासुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुन्तुदः संहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यन्ति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुस्तथा ददाति राहुस्तस्मै यः पठते स्तोत्रमुत्तमं सततं पठते यस्तु
जीवेत वर्षशतं नरः। श्रीकेतुस्तोत्रम् संहिकेयो धूमनाम दीर्घांगो बहुरूपवान् स्कंदरूपतनुः केतुर्महाभीमग्रहो ग्रहः शेषग्राहाख्यो नवग्रहश्चेति द्विजोत्तमा केतुना न चारुनामानि कथितानि मया तव केतुप्रीतिकरण्याहु पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाग्रहस्तस्य सूर्यचन्द्रादयो द्विज धनं धान्यं धरां धर्मं कीर्तिर्मायुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददति ध्रुवं दुःस्वप्ननाशनाः सर्वे ज्ञातिश्रेष्ठप्रसाधकाः पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः। श्रीनवग्रहस्तोत्रम् जपाकुसुमसङ्कासं कासपेयं महाद्युतिं तमूरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधे शङ्खतुषाराभं श्रीरुदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं धरणे गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतां त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दवृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिका गर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारीन्द्रपाणां च भवेद्दुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजाः पीडास्तस्कराग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः।